श्रीसूर्याष्टकस्तोत्रम् श्रीगणेशाय नमः। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मने यन्मण्डलं दीप्तिकरं विशालम् रत्नप्रभं त्रिपुरमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातुमातत्सवितुर्वरण्यं यन्मण्डलं देवगणेषु पूजितं विप्रेस्तुत्यं भावमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्य पुनातु मातत्सवितुर्वरण्यं यन्मण्डलं ज्ञानघनं त्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमय दिव्यरूपं पुनातु मातत्सवितुर्वरण्यं यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मातत्सवितुर्वरण्यं यन्मण्डलं व्याधिविनाशदक्षं यद्रोग्यजोषामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्व पुनातु मातत्सवितुर्वरण्यं यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्गा यद्योगितो योगजुषां च सङ्घा पुनातु मातत्सवितुर्वरण्यं यन्मण्डलं सर्वजनेषु पूजितं ज्योतिष्य कुर्यादिह मत्स्यलोके यत्कालकल्पक्षयकारणं च पुनातु मातत्सवितुर्वरण्यं यन्मण्डलं विश्वसृजां प्रसिद्धम् उत्पत्तिरक्षाप्रलये प्रगल्भं यस्मिन् जगत्संहरतेऽखिलं च पुनातु मातत्सवितुर्वरण्यं यन्मण्डलं सर्वगतस्य विष्णोरात्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरे योगपथानुगम्यं पुनातु मातत्सवितुर्वरण्यं यन्मण्डलं वेदविदा स्मरति पुनातु मातत्सवितुर्वरण्यं यन्मण्डलं वेदविदोपगीतं यद्योगिनां योगपथानुगम्यं तत्सर्ववेदं प्रणमामि सूर्य पुनातु मातत्सवितुर्वरण्यं मण्डलात्मकमिदं पुण्यं यः पठेत् सततं नरः सर्वपापविशुद्धात्मा सूर्यलोके महीयते इति श्रीमदादित्यहृदये मण्डलात्मकं स्तोत्रसम्पूर्णं शुभं भवतु।